रागादि रोगान् सततानुशपान् अशेषकाय प्रसृतान् शेषान् औत्सुक्य मोहारतिदायं जघान यो पूर्व वैद्याय नमोऽस्तु तस्मै। अष्टांग हृदयम् सूत्रस्थानम् चतुर्दशोऽध्यायः अथातो द्विविधोपक्रमणीयम् अध्यायं व्याख्यास्यामः। इतिहस्माहु रात्रेयादयो महर्षयः उपक्रम्यस्य हि द्वित्वा द्विधैव उपक्रमो मतः एकस्संतर्पणस्तत्र द्वितीयश्चापतर्पणः ब्रूहणोल्लङ्घनश्चेति तत्पर्यायावुदारुतौ ब्रूहणैर्यद्बृहत्वाय लङ्घनोल्लाघवाय यत् देहस्य भवतः प्रायो भौमापमितरच्यते स्नेहनौ रूक्षणं कर्म स्वेदनौ स्तम्भनं च यत् भूतानां तदपि द्वैध्या द्वितयन्नाति वर्तते शोधनौ शमनं चेति द्विधा तत्रापि लङ्घनं यदीरयेद् बहिर्दोषान् पञ्चधा शोधनं च तत् निरूहो वमनं काय शिरोरेको स्रविश्रुतिः न शोधयति यद्दोषान् समान्नोद्दीरयत्यपि समीकरोति विषमान् शमनन्तच्च सप्तधा पाचनं दीपनं क्षुत्रुव्यायामातपमारुताः ब्रूहणौ शमनं त्वेव वायोः पित्तानिलस्य च ब्रूहयेत् व्याधिभैषज्ज मद्यस्त्रीशोककर्षितान् भाराधो रक्षत क्षीण रूक्ष दुर्बल वातलान् गर्भिणी सूतिका बाल वृद्धान् ग्रीष्मे परानपि मांसक्षीरसिता सर्पिर्मधुरस्निग्धबस्तिभिः स्वप्नशय्या सुखाभ्यङ्ग स्नान निवृतिहर्षणैः मेहामदोषातिस्निग्ध ज्वरोरुस्तम्भकुष्ठिनः विसर्प विद्रदिप्लीह शिरः कण्ठाक्षिरोगिणः स्थूलांश्च लङ्घयेन् नित्यं शिशिरे त्वपरानपि तत्र संशोधनस्थौल्य बलपित्तकफारिकान् आमदोषज्वरच्छर्दि अतिसाररुदामयैः विबन्धगौरवोद्गाररुल्लासादिभिरातुरान् मध्यस्थौल्यादिकान् प्रायः पूर्वं पाचनदीपनैः एभिरेवामयैरार्तान् हीनस्थौल्यबलादिकान् शुतृष्णान् निग्रहैर्दोषैस्त्वार्तान् मध्यबलैर्दृढान् समीरणातपायासैः किमुतालपबलैर्नरान् न ब्रूहयेत् लङ्घनीयान् ब्रूह्यास्तु मृदु लङ्घयेत् ब्रूहिते स्याद्बलं पुष्टित् तत्साध्यामय संशयः विमलेन्द्रियतया सर्गो मलानां लाघवं रुचिः शुत्रुत्सहोदयः शुद्ध हृदयोद्गारकण्ठता व्याधिमार्दवमुत्साहस्तन्द्रानाशश्च लङ्घिते अनपेक्षितमात्रादि सेविते कुरुतस्तु ते अतिस्थौल्यातिकार्षादिन् वक्षन्ते ते च सौषधाः रूपन्तैरेव च ज्ञेयम् अतिब्रूहितलङ्घिते अतिस्थौल्यापचीमेह ज्वरोदरभगन्धरान् काससन्न्यासकृच्छ्राम कुष्ठादीनतिदारुणान् तत्र मेदो निलश्लेष्म नाशनं सर्वमिष्यते कुलत्थजूर्णश्वामाक यवमुद्गमधूदकम् मस्तुदण्डाहतारिष्ट चिन्ताशोधनजागरम् मधुना त्रिफलाल्लीहाद्गुडुचीमभयाङ्घनम् रसाञ्जनस्य महतः पञ्चमूलस्य गुग्गुलोः शिलाजतु प्रयोगस्य साग्निमन्थरसोहितः विडङ्गन्नागरं क्षारः कालरोहरजो मधु यवामलकचूर्णं च योगोतिस्थौल्यदोषजित् व्योषकट्ववराशिग्रु विडङ्गातिविशास्थिरा हिङ्गुसौवर्चला जाजी यवानी धान्यचित्रकाः निशे बृहत्यौ हपुषा पाठामूलञ्च केम्बुकान् एषाञ्चूर्णमधुघृतं तैलञ्च सदृशांशकं सक्तुभिः षोडशगुणैर्युक्तं पीतं निहन्ति तत् अतिस्थौल्यादिकान् सर्वान् रोगान्नन्यांश्च तद्विधान् रुद्रोगकामलाश्वित्र श्वासकासगलग्रहान् बुद्धिमेधा स्मृतिकरं सन्न्यस्याग्नेश्च दीपनम् अतिकार्षं भ्रमःकास तृष्णाधिक्यमरोचकः स्नेहाग्निनिद्रादृक्श्रोत्र शुक्रौ जक्षुत्स्वरक्षयः वस्तिरुन्मूर्धजङ्घोरु त्रिकपार्श्वरुजाज्वरः
प्रलापोर्ध्वानिलग्लानि छर्दिपर्वास्थिभेदनम् वर्चो मूत्रग्रहाद्याश्च जायन्तेति विलङ्घनात् कार्षमेव वरौ स्थौल्यात् न हि स्थूलस्य भेषजम् ब्रूहणौ लङ्घनं वालम् अतिमेदोऽग्निवातजेत् मधुरस्निग्धसौहित्यैर्यत्सौख्येन च नश्यति ब्रूहणं लङ्घनं वालम् अतिमेदोऽग्निवातजेत् मधुरस्निग्धसौहित्यैर्यत्सौख्येन च नश्यति कृषिमास्थविमान्त्यन्तविपरीतनिषेवणैः योजयेद्ब्रूहणं तत्र सर्वपानान्न भेषजम् अचिन्तया हर्षणेन ध्रुवं सन्तर्पणेन च स्वप्नप्रसङ्गाच्चकृशो वराह इव पुष्यति न हि मांससमं किञ्चित् अन्यद्देह बृहत्त्वकृत् मांसारमांसं मांसेन संहृतत्वात् विशेषतः गुरुचातर्पणौ स्थूले हि विपरीतं हितं कृशे यवगोधूममुद्भयोस्तद्योग्याहितकल्पनम् दोषगत्यातिरिच्यन्ते ग्राहिभेद्यादिभेदतः उपक्रमान् ते द्वित्वाद्भिन्ना अपि गदा इव इति सूत्रस्थाने द्विविधोपक्रमणीय अध्यायः।